मूर्तये नमः। ॐ अश्वनीश्वराय नमः। ॐ सर्वज्ञाय नमः। ॐ परमात्मने नमः। ॐ सूर्याग्निरोचनाय नमः। ॐ हविषे नमः। ॐ यज्ञमजाय नमः। ॐ पञ्चवक्त्राय नमः। ॐ सदाशिवाय नमः। ॐ विश्वेश्वराय नमः। ॐ वीरभद्राय नमः। ॐ गणनाथाय नमः। ॐ त्रयःपदये नमः। ॐ हिरण्यरेतसे नमः। ॐ दुर्दर्शाय नमः। ॐ गिरीशाय नमः। ॐ गिरीशाय नमः। ॐ अनन्दाय नमः। ॐ भुजङ्गभूषणाय नमः। ॐ गर्भाय नमः। ॐ गिरिधन्विने नमः। ॐ प्रियाय नमः। ॐ अष्टमूर्तये नमः। ॐ अनेकात्मने नमः। ॐ सात्विकाय नमः। ॐ सुविग्रहाय नमः। ॐ शाश्वताय नमः। ॐ खण्डवर्षवे नमः। ॐ अजाय नमः। ॐ पाश्विमोचकाय नमः। ॐ कृतिवाससे नमः। ॐ पुरहरातजे नमः। ॐ भगवते नमः। ॐ प्रथमाधिपाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ मोक्षं तन्ववे नमः। जगद्भ्यापिने नमः। ॐ जगद्गुरवे नमः। ॐ विनोङ्केशाय नमः। महासेनाय नमः। ॐ जनकाय नमः। ॐ चारुक्रमाय नमः। ॐ रुद्राय नमः। ॐ भूतपदये नमः। ॐ स्थानवे नमः। ॐ अहिर्वग्न्याय नमः। ॐ दिगम्बराय नमः। ॐ मृडाय नमः। ॐ पशुपतये नमः। ॐ देवाय नमः। ॐ महादेवाय नमः। ॐ अव्यक्ताय नमः। ॐ हरये नमः। ॐ पुष्पदन्तविधे नमः। ॐ भगनेत्रविधे नमः। ॐ अपवर्गप्रदाय नमः। ॐ व्यग्रहाय नमः। ॐ अभ्यक्ताय नमः। ॐ अनन्ताय नमः। ॐ दक्षाद्वरहराय नमः। ॐ सहस्राक्षाय नमः। ॐ तारकाय नमः। ॐ हराय नमः। ॐ सहस्रपदे नमः। ॐ श्री परमेश्वराय नमः। धूपं दीपं। ॐ जातिः तिर्वीरसमहसे बभूवदे धनो दयास्मान् स्वरयक्मया परिभुज भरिते धन्वहे। तिरस्मा प्रणक्तु विश्वतः। अथो यायिगुदिस्तवारे अस्मिन् निदेहिता।